वालिपुत्राय धृतिमान् अङ्कदायाङ्गते ददौ मणिप्रवरजुष्टां च मुक्ताहारमनुत्तमं सीतायै प्रथौधौ रामः चन्द्ररश्मि समप्रभुम् अरजे वासासि दिव्ये शुभान्या परनाननि च अवेक्षमाना वैदेही प्रदथो वायुसूनवे अवमुच्यात्मनः कण्ठात् हारं जनकानन्दिनी अवैक्षत हरिन् सर्वान् भर्तारां च मुहुर्मुहुः तामिङ्गितज्ञ सम्प्रेक्ष्य बभाषे जानकात्मजां प्रदेहि सुभगे हारं यस्य तुष्टासि भामिनी पौरुषं विक्रमो बुद्धिः यस्मिन्नेतानि सर्वशः ददौ सा वायुपुत्राय तं हारमसिते क्षण हनुमांस्तेन हरणे शुशुभे वानरार्षभः चन्द्रांशुशयगौरेण श्वेताभ्रेण यदा चलः ततोद्विविधमैन्दाभ्यं नीलाय च परन्तपः सर्वान् कामगुणान् वीक्ष्य प्रपदौ वसुधाधिपः सर्ववानरवृद्धाश्च ये चान्ये वानरेश्वरः वासोभिर्भूषणैश्चैव वासोभिर्भूषणैश्चैव यथार्हं प्रतिपूजितः विभीषणोदसुग्रीवो हनुमान् जाम्बवांस्तथा सर्ववानरमुख्याश्च रामेण क्लिष्टकर्मणा यथार्हं पूजिताः सर्वैः कामैः रत्नैश्च पुष्कलैः प्रहृष्टमनसः सर्वे जग्मुरेव यथागतं दृष्ट्या सर्वे महात्मानं तदैस्ते प्लवगर्षभः विसृष्टा पार्थिवेन्द्रेण किष्किन्धाम्यभ्युपागमन् सुग्रीवो वानरश्रेष्ठो दृष्ट्वा रामाभिषेचनं लब्ध्वा कुलधनं राजा लङ्कां प्रायुद्विभीषणः स्वराज्यमखिलं शासन् निहतारिर्महायशः स्वराज्यमखिलं शासन् निहतारिर्महायशः स्वराज्यमखिलं शासन् निहतारिर्महाशयः निहतारिर्महायशः निहतारिर्महायशः राघवः परमोदारः शासस परायमुदा उवाच लक्ष्मणं रामो धर्मज्ञं धर्मवत्सलः आतिष्ठ धर्मज्ञ माय सहीमां गां पूर्वा राजा दुष्यितां फलेन तुल्यं माया त्वं पितृभिः धृताय ताम् एव राज्य दुरमुद्वहस्वः सर्वात्मना पर्यनुनीयमानो यथा न सो मितृपैति योगं नियुज्यमानोऽपि च यो वा राज्ये ततोऽभ्यासिञ्च भरतं महात्मा पौण्डरीकाश्वमेधाभ्यां वाजपेयेन च सकृत् अनैश्च विविधैर्ज्ञ अयाचत् पार्थिवर्षभः राज्यं दशसहस्राणि प्राप्य वर्णानि राघवः शताश्वमेधानाजह्रे सदाश्वन् भूरिदक्षिणान् अजानूलं बबाहुस महास्कन्दः प्रतापवान् लक्ष्मणानुचरो रामः पृथिवीमस्वपालयत् राघुवश्चापि धर्मात्मा प्राप्य राज्यमनुत्तमम् इजे बाहुविधैराग्ने ससुहृद् ज्ञातिबान्धवः न पर्यदेवान् विधावा न च
व्यालकृतिं भयं न व्याधिचं भयं वापि रामे राज्यं प्रशासति निर्दसूर्य भवलोको न नर्दः कञ्चिदस्पृशत् न चस्मा वृद्धा बालानां प्रेतकार्याणि कुर्वते सर्वमुदिता मेवासीत् सर्वो धर्मपरोऽभवत् राममेवानुपश्यन्तो नाभ्यहिंसन् परस्परम् आसान् वर्षसहस्राणि तदा पुत्रसहस्रिणः निरामाय विशोकाश्च रामे राज्यं प्रशासति रामो रामो राम इति प्रजानामभवं कदा रामो रामो राम इति प्रजानामभवन् कदा रामभूतं जगद्भूता रामे राज्यं प्रशासति नित्यपुष्प नित्यफलः तरवः स्कन्दविस्मृतः काले वर्षी च पर्जन्यः सुखस्परश्च मारुतः ब्राह्मणः क्षत्रियः वैश्यः शूद्रो लोभविवर्जितः स्वकर्मसु प्रवर्तन्ते तुष्टा सर्वैर्व कर्मभिः आसान् प्रजाधर्मरता रामे शासति न श्रुता सर्वे लक्षणसम्पन्नः सर्वे धर्मपरायणः दशवर्षसहस्राणि दशवर्षशतानि च दशवर्षशतानि च भ्रातृभिः सहितः श्रीमान् रामो राज्यमकारयत् धर्मं यशस्या मायुष्यं राज्ञां च विजयावहाम् आदिकाव्यमिदं त्वर्षं पुरा वाल्मीकिना कृतं यः पठेश्च नुह्यलोके नरः पापात् विमुच्यते पुत्र कामस्तु पुत्रान् वै धनकामो धनानि च यः पठेत् शृणुयालोके यः पठेत् शृणुयालोके नरः पापात् विमुच्यते पुत्रकामस्तु पुत्रान् वै धनकामो धनानि च लभते मनुजो लोके श्रुत्वा रामाभिषेचनं महीं विजयते राजा रिपुश्चाप्यतिष्ठति महीं विजयते राजा रिपुंश्चाप्यतिष्ठति लभते मनुजो लोके श्रुत्वा रामाभिषेचनं महीं विजयते राजा रिपुंश्चाप्यतिष्ठति राघवेन यथा माता सुमृता लक्ष्मणेन च भरतेनैव कैकेयी जीवपुत्र सदा स्त्रियः श्रुत्वा रामायणमिदं दीर्घमायुश्च विन्दति रामस्य विजयं चैव सर्वमक्लिष्टकर्मणः शृणोति यः इदं काव्यम् अर्षां वाल्मीकिना कृतं शताधानो जितक्रोधो दुर्गान्यतिदरत्यसौ समागाम्य प्रवासन्ते लभते चापि बान्धवैः प्रार्थिंश्चांश्च वरान् सर्वान् प्राप्नुयादिह रघुवत् श्रवणेन सुराः सर्वे प्रीयन्ते सम्प्रशृणुत्वं विनायकश्च शाम्यन्ति गृहे तिष्ठति यस्य वै विजयते महीं राजा प्रवासी स्वस्तिमान् व्रजेत् स्त्रियो रजस्वालाः श्रुत्वा पुत्रान् सूयरनुत्तमान् पूजयंश्च पठंश्चैमम् इतिहासं पुरातनं सर्वपापात् प्रमुच्यते दीर्घमायुरवाप्नुयात् प्रणम्य शिरसा नित्यं स्तोतव्यं क्षत्रियैर्द्विजात् ऐश्वर्यं पुत्रलाभश्च भविष्यति न संशयः रामायणमिदं कृत्स्नं शृणुत्वः पठता सदा
प्रीयते सततं रामः स हि विष्णुः सनातनः प्रीयते सततं रामः स हि विष्णुः सनातनः रामायणमिदं कृत्स्नं रामायणमिदं कृत्स्नं शृण्वतः पठता सदा रामायणमिदं कृत्स्नं शृणुत्वतः पठा सदा प्रीयते सततं रामः स हि विष्णुः सनातनः प्रीयते सततं रामः स हि विष्णुः सनातनः आदिदेवो महाबाहु हरिर्नारायणः प्रभुः आदिदेवो महाबाहु हरिर्नारायणः प्रभुः साक्षात् रामो रघुश्रेष्ठो शेषो लक्ष्मण उच्यते कुटुम्ब वृद्धिं धनधान्य वृद्धिं श्रियश्च मुख्या श्रियश्च मुख्या सुखमुत्तमं च श्रुत्वा शुभं काव्यमिदं महर्दं प्राप्नोति सर्वं भुवि चार्दसिद्धम् आयुष्यमारोग्यकरं यशस्यं सौभ्रातृकं बुद्धिकरं सुखं च श्रोतव्य मेथनियमेन सद्भिः श्रोतव्य मेथनियमेन सद्भिः अज्ञानमोजस्करमृद्धैः कामैः एवमेतत् पुरा वृत्तम् आख्यानं भद्रमस्तु वः प्रव्याहरत विस्रब्धं बलं विष्णु प्रवर्ततम् एवमेतत् पुरा वृत्तम् आख्यानं भद्रमस्तु वः प्राव्यहरत विस्रब्धं बलं विष्णु प्रवर्ताथं देवाश्च सर्वे तुष्यन्ति श्रवणात् ग्रहाणात् तदा देवाश्च सर्वे तुष्यन्ति श्रवणात् ग्रहाणात् तदा देवश्च सर्वे तुष्यन्ति श्रवणात् ग्रहाणात् तदा रामायणस्य श्रवणात् तुष्यन्ति पितरस्तथा देवश्च सर्वे तुष्यन्ति श्रवणात् ग्रहाणात् तदा देवश्च सर्वे तुष्यन्ति श्रवणात् ग्रहाणात् तदा रामायणस्य श्रवणात् तुष्यन्ति पितरस्तथा भक्त्या रामस्य ये चेमं संहितां ऋषिणा कृतं लेखयन्तीह च नरः तेषां वासः त्रिविष्टपे इत्येषि श्रीमद् रामायणे वाल्मीकेः आदिकाव्ये युद्धकाण्डे श्रीरामपट्टाभिषेको नाम अन्तिमः सर्गः श्रीरामपट्टाभिषेकम् ओम श्री रामचंद्राय नमः ओम श्री रामचंद्राय नमः ओम श्री रामचंद्राय नमः नो